नमस्कारः। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठेन आयोजिते अर्पित आनलाइन पुनश्चर्या पाठ्यचर्या इत्यस्मिन् कार्यक्रमे भवतां सर्वेषां हार्दिकं स्वागतम्। अहं चांदकिरणः। पूर्वम् अहं देहली विश्वविद्यालयस्य शिक्षाशास्त्र विभागे कार्यं करोमि स्म। अधुना संस्कृत संवर्धन प्रतिष्ठाने शैक्षणिकं कार्यं पश्यामि। अस्मिन् सत्रे वयं संस्कृत वाङ्मये शैक्षिकं नेतृत्वम् इति विषये सम्बद्धां परिचर्चां करिष्यामः। सुविदितमेव यत् शिक्षा काचित् उद्देश्यपूर्णा रचनाशीला च प्रक्रिया मन्यते। एतेषां उद्देश्यानां लक्ष्यानां वा प्राप्त्यर्थं समाजेन विभिन्नानां संस्थानां स्थापना कल्पिता। भावि समाजस्य स्वरूपं दिशां च मनसि निधाय प्रायः मन्यते एव यत् एतासु संस्थासु शैक्षिकसंस्थानां किञ्चित् विशिष्टं स्थानं महत्त्वं च अस्ति। अनेन सह एतद् अपि अनुभूयते यत् शिक्षासंस्थासु तादृशस्य परिवेशस्य निर्माणस्य आवश्यकता अस्ति यया शिक्षायाः लक्ष्याणि उद्देश्यानि वा प्राप्तुं समाजः समर्थः सफलः च भवेत्। अनया दृष्ट्या शिक्षाप्रक्रियायां कौशलयुक्तस्य शैक्षिकस्य नेतृत्वस्य एव आवश्यकता सदैव अनुभूता। शैक्षिकं नेतृत्वम् इत्यनेन अभिप्रायः अस्ति शिक्षायाः लक्ष्याणि उद्देश्यानि वा प्राप्तुं शिक्षासंस्थासु अनुकूल प्रेरक परिवेशनिर्माणकौशलम् इति। नेतृत्वविषये प्रायः मन्यते एव यत् असेन्शली लीडर्शिप् इस् द आर्ट् एण्ड् सैन्स् आफ् मेकिङ्ग् थिङ्ग्स् हेपन्। शिक्षकस्य शिक्षिकाया वा प्रमुखं प्रकार्यं बालानां सर्वाङ्गीण विकासः इति अस्ति, यथा शारीरिकं प्राणिकं भावात्मकं बौद्धिकम् एवञ्च आध्यात्मिकम् इति। अतः नेतृत्वस्य अपि अनेके आयामाः सन्ति। वयम् अत्र पश्यामः शारीरिकः आयामः, प्राणिकः आयामः, मानसिकः आयामः, बौद्धिकः आयामः, आध्यात्मिकः आयामः। वस्तुतः तैत्रियोपनिषदि बहु सुन्दररूपेण कोशीयविकासदृष्ट्या इदं स्पष्टीकृतम् अस्ति। शिक्षावल्यां पञ्चकोशानां चर्चा अस्ति। पूर्वम् अन्नमयः कोशः, पुनः प्राणमयः कोशः, तत्पश्चात् मनोमयः कोशः, पुनः विज्ञानमयः कोशः, अन्ते च आनन्दमयः कोशः। वस्तुतः नेतृत्वदृष्ट्या भारतीयपरम्परायां शिक्षकस्य शिक्षिकायाः वा विभिन्नानि कार्याणि सुचिन्तितानि। बहु सुन्दररूपेण यथा उक्तम् एकस्मिन् श्लोके, प्रेरकः सूचकश्चैव वाचको दर्शकस्तथा शिक्षको बोधकश्चैव षड् एते गुरवः स्मृतः। अनेन सह एव कुशलनेतृत्वार्थम् अनेके गुणः अपि उक्ताः, यथा यः अपि नेता अथवा या अपि नेत्री भवेत् सः सा वा विनयशीलः, विनयशीला वा भवेत्। एवमेव अन्ये गुणः अपि सुव्यक्तः। एतेषां प्रकारचतुष्टयम् अपि उक्तम्। पश्यामः, नेता विनीतो मधुरस्त्यागी,
दक्षः प्रियं वदः रत्नलोकः शुचिर्वाग्मी रूढ वंशस्थिरो युवा। प्रकार चतुष्टयम् कथम् नेता चतुर्विधोऽसौ धीरोदात्तश्च धीर ललितश्च धीर प्रशांत नामा ततश्च धीरोधत्तः ख्यातः। इदं सुस्पष्टमेव यत् शैक्षिके क्षेत्रे शिक्षकः शिक्षिकः प्राचार्यः प्रबंधकः इत्यादयः एव नेतृत्वरूपेण विराजन्ते। भावी समाजस्य स्वरूपस्य निर्धारणार्थं या शिक्षा व्यवस्था कल्पिता तस्याः नेतृत्वं एतेषाम् एव हस्ते भवति। इदमपि सुस्पष्टमेव यत् अद्य ये छात्राः सन्ति ते ताः वा तस्य भावी समाजस्य नेतारः एव भविष्यन्ति यस्मिन् वयं सामान्य नागरिकाः भविष्यामः। अतः वयं कीदृशं समाजम् इच्छामः इति अस्माभिः अद्य एव निर्णयः स्वीकरणीयः। इदमपि ध्यातव्यं यत् संस्कृतस्य विशालवाङ्मयम् अस्मान् विभिन्नैः प्रकारैः बोधयति। प्रथमसिद्धान्तरूपेण मनुष्यस्य महत्त्वस्य सन्दर्भे स्मारयति यत् अस्मिन् संसारे प्रत्येकं मनुष्यः ऊर्जायाः स्रोत एव। अतः तस्य तस्याः वा सम्मानम् अपेक्षितम्। स्पष्टरूपेण घोषितम् अमन्त्रमक्षरं नास्ति, नास्ति मूलम् अनौषधम्, अयोग्यः पुरुषो नास्ति, योजकस्तत्र दुर्लभः। हिन्द्यां बहु सुन्दररूपेण अनुवादः अपि कृतः। कोई ऐसा वर्ण नहीं जिसका प्रयोग मंत्र के रूप में न किया जा सके। कोई ऐसा मूल नहीं जिसका औषधि के रूप में प्रयोग न किया जा सके। इसी प्रकार कोई अयोग्य पुरुष नहीं, परंतु अच्छे योजनाकारों की उपलब्धि ही कठिन है। आंग्ल भाषाया उक्तम देर इज नो अल्फाबेट दैट कैन नॉट बी यूज एज ए मंत्र, नो रूट और हर्ब दैट कैन नॉट बी यूज एज ए मेडिसिन, नो मैन इज यूजलेस बट द प्लानर एंड यूजर ऑफ दीज रिसोर्सेज द मैनेजर। ईशोपनिषदि इष्यते यत् अस्माभिः एतादृशस्य सत्यस्य दर्शनं करणीयमेव। कीदृशस्य सत्यस्य? या ऊर्जा जनेषु विद्यते मानवे विद्यते, परंतु तत्र बाधाः सन्ति। अतएव बाधारूपेण यानि कानि तत्वानि विद्यन्ते तानि दूरी करणीयानि एव। एतादृशी प्रार्थना अपि कृता। पश्यामः हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखं तत्त्वं पूषण अपावृणु सत्यधर्माय दृष्टये। शिक्षा इत्यनयः कः अभिप्रायः इत्यस्मिन् सन्दर्भे स्वामिना विवेकानन्देनापि समानरूपेण उक्तम्। एजुकेशन इज द मैनिफेस्टेशन ऑफ विदिन। वस्तुतः एषः विचारः सार्वकालिकः सार्वभौमिकः एव। समकालीने युगे अपि समान रूपेण एव वैश्विक स्तरे डेलॉर्स समिति इत्यस्याः प्रतिवेदने अपि इदम् एव अभिव्यक्तम् यत् शिक्षा मानवस्य अन्तःकरणे विराजितायः ऊर्जायः प्रस्फुटीकरणमेव। तत् वयं पश्यामः। डेलॉर्स कमिशन्स यत् रिपोर्ट अस्ति, प्रतिवेदनम् अस्ति, तस्य नाम अस्ति ट्रेजर विदिन।
अंतः निष्ठ इति यदि कथयामः, यह कोशः वर्तते। इदं प्रतिवेदनं यूनेस्को द्वारा प्रकाशितम् आसीत्। एतदनुगुणमेव अग्रे अपि उक्तं यत् पश्यतु कियत् सुन्दररूपेण, द कमीशन एफर्म्स इट्स बिलीफ दैट एजुकेशन हैज ए फंडामेंटल रोल टू प्ले इन पर्सनल एंड सोशल डेवलपमेंट। केवलम सोशल न, केवलम पर्सनल न, अपितु पर्सनल एंड सोशल डेवलपमेंट, वैयक्तिक विकास अपि सामाजिक विकास अपि। तत्र पुनः उक्तम, वन ऑफ द प्रिंसिपल मीन्स अवेलेबल टू फोस्टर ए डीपर एंड मोर हार्मोनियस फॉर्म ऑफ ह्यूमन डेवलपमेंट एंड देयर बाई टू रिड्यूस पॉवर्टी एक्सक्लूशन इग्नोरेंस ऑपरेशन एंड वार। कह भी प्राय अर्थात शिक्षा एव मानवस्य सर्वांगीणस्य विकासस्य प्रक्रिया इति। अनेन सह एव ईशा न केवलं समाजस्य अज्ञानं निधनतां कुंठां वा दूरीकृत्य विकासस्य मार्गं आलोकयति, अपितु युद्धस्य आशंकां अपि निराकरोति, शान्तिः च मार्गं उद्घाटयति। अनेन प्रतिवेदनेन शिक्षाया लक्ष्याणि केन प्रकारेण उक्तानि वयं पश्यामः। चत्वारि सोपानानि सन्ति, लर्निंग टू नो, लर्निंग टू डू, लर्निंग टू लिव टुगेदर, लर्निंग टू बी। कः अभिप्रायः? अभिप्रायः एषः अस्ति, शिक्षायाः नेतृत्वदातृभिः आयोजकैः विचारणीयं यत् आधुनिके युगे शिक्षायाः प्रयोजनानि सन्ति, ज्ञान हेतु शिक्षा, कर्म हेतु शिक्षा, सम्मिल्य वास हेतु शिक्षायाः, मानवतः च संरक्षणम् इत्यर्थमपि शिक्षाया। उक्तमेव यत् एते सर्वे सिद्धान्तः मूलतः अस्माकं संस्कृतवाङ्मयात् एव स्वीकृतः। तत् वयं जानीमः, ज्ञानस्य विषये अनेकवारं अनेकेषु स्थलेषु चर्चा कृता अस्ति। ज्ञानस्य कृते एव जीवनं तत्र वर्तते, कर्मण्येवाधिकारस्ते इति कर्मचर्चा तत्र वर्तते। एवमेव सुन्दररूपेण अग्रे वयं द्रक्ष्यामः अपि ऋग्वेदस्य मन्त्रः सङ्गच्छध्वं संवदध्वं संवो मनांसि जानताम् इत्यस्मिन् यः भावः निहितः सः एव सम्मिल्य वासः। पुनः सुन्दररूपेण अस्माकं ग्रन्थेषु अस्ति मनुर्भवः अर्थात् मानवतायाः कृते शिक्षा इति। अतः नेतृत्वदातुः व्यक्तित्वं कीदृशं भवेत् इत्यस्मिन् सन्दर्भे संस्कृतसाहित्ये विभिन्नानि अन्यानि कथनानि अपि उक्तानि। यथा वयं पूर्वं चर्चां कृतवन्तः, अमन्त्रमक्षरं नास्ति, नास्ति मूलम् अनौषधम्, अयोग्यो पुरुषो नास्ति, योजकस्तत्र दुर्लभः। अग्रे पश्यामः, पश्यन्तु, यः अपि नेता भवेत् सः किं पश्येत्? प्रत्येकं जनः मूलतः ऊर्जया युक्तः अस्ति, सः अयोग्यः न इति सुन्दररूपेण उक्तम् अस्ति। अतैव किं कार्यं यः नेतृत्वं यच्छति तस्य कृते कार्यं दत्तम्, यो यस्मिन् कर्मणि कुशलः तं तस्मिन्नेव योजयेत्, इदं कार्यमेव अस्ति योजकस्य। हिंदी भाषया अपि यदि वयं पश्यामः, जो व्यक्ति जिस क्षेत्र में निपुण है उसे उसी प्रकार के कार्य में योजित करना चाहिए। ए पर्सन हु इज स्पेशलिस्ट इन सम स्फीयर शुड बी असाइंड द सेम वर्क। अग्रे पुनः पश्यामः, स्वभाव विषय,
नेता कीदृशः भवेत् सः पश्येत् कस्य मानवस्य कीदृशः स्वभावः। यतः सर्वस्य हि परीक्ष्यन्ते स्वभावः नेतरे गुणः, अतीते हि गुणान् सर्वान् स्वभावो मूर्ध्नि वर्तते। स्वभाव की ही परीक्षा की जाती है, अन्य गुणों की नहीं। सभी अन्य गुणों को त्याग कर स्वभाव ही ऊपर मस्तक पर रहता है। एवरीवन्स इनहेरेंट नेचर नीड्स टू बी एग्जामिन्ड एंड नॉट अदर क्वालिटीज। ट्रांसेंडिंग ऑल अदर क्वालिटीज द इननेट नेचर रिमेन्स पैरामाउंट। पुनः उक्तम, मित्र भावः भवेत्, प्रत्येकं मम मित्रमस्ति, कोऽपि शत्रु नास्ति। अनेकेषु स्थलेषु उक्तम अस्ति, यजुर्वेदे तु अत्यंत सुंदर रूपेण उक्तम, मित्रस्य चक्षुषा समीक्षा महे, यापि नेतृत्वं यच्छति अथवा यापि नेतृत्वं यच्छति मित्र भावः तस्मिन् तस्यां वा नेतः एव। हम सब परस्पर मित्र भाव से चिंतन करें। समीक्षा केवलं दर्शनम न, चिंतनमपि। यथा पूर्वम उक्तम आसीत् ऋग्वेदस्य मंत्रे कथम कल्पना कृता अस्ति अद्यतनस्य युगस्य कृते यत्र अधुना सर्वे किंचित् विच्छिन्नः भवन्ति। तत्र उक्तम आसीत् संगच्छध्वं संवदध्वं संवो मनांसि जानतां। समानो मंत्रः समिति समानि, समानं मनः सह चित्तमेषां, समानं मंत्रम अभिमंत्रये वह सामानेन वो हविषा जुहोमि। समानमस्तु वो मनो यथा वह सुसहासति। मिलकर चलो, मिलकर बोलो, एक दूसरे के मन को समझो, आपस में मिलकर विचार मंथन करो। आप सबका लक्ष्य समान हो, परस्पर मिलकर व्यवहार करो। समान उद्देश्य को सामने रख कर आप सबकी प्रार्थनाएं समान रूप से मिलजुल कर हों। आप सबके विचारों, हृदयों व कार्यों में समानता हो, मिलजुल कर रहने की शक्ति प्राप्त हो। कियत सुंदर रूपेण उक्तम अस्ति, वॉक टुगेदर, टॉक टुगेदर, अंडरस्टैंड ईच अदर, फॉलो ए कॉमन गोल, ऑल योर प्रेयर्स एंड डिजायर्स बी सिमिलर एंड फॉर कॉमन गुड्स। गेट टुगेदर, बी यूनाइटेड इन थॉट, वर्ड्स एंड डीड्स। लेट देयर बी वननेस इन योर हार्ट्स एंड माइंड्स। रिजॉल्व टू लिव म्यूचुअल कोऑपरेशन। कियत सुंदर रूपेण पुनः उक्तम अस्ति, प्रेरणा दत्ता, उत्तिष्ठत जाग्रत प्राप्य वरान निबोधत। उठो, जागो, लक्ष्य प्राप्ति तक बढ़ते चलो। अराइज, अवेक, मूव टिल द गोल इज अचीव्ड। नेतः तादृशः भवति। पुनः एकम कथनम पुनः पुनः उक्तम, सर्वत्र उक्तम, सर्वदा उक्तम, साहित्ये कुत्र न उक्तम, शतपथ ब्राह्मणे तो पुनः पुनः उक्तम अस्ति, स्वाध्यायान मा प्रमदः। विभिन्न प्रकार ही उक्तम अस्ति। अहम इदमपि पश्यामि तैत्रियोपनिषदि, सुंदर रूपेण इदम कथनम आगच्छति, स्वाध्यायान मा प्रमदः। यह कोऽपि या कापि नेता भवति, नेत्री भवति, तस्य अथवा तस्य स्वभाव कीदृशः भवेत्, सर्वत्र पश्येत् सः अथवा सा। यदि कोऽपि किमपि बालः अपि किमपि वदति, परन्तु अस्माकं जीवनस्य कृते अस्ति, तस्य बालकस्य अथवा तस्य बालिकायाः अपि विचारः श्रोतव्यः। अतीव सुंदर रूपेण उक्तम्, आ नो भद्रः करतवो यन्तो विश्वतः। शुभ विचार सभी दिशाओं से आए। लेट नोबल थॉट्स कम फ्रॉम ऑल द डायरेक्शंस। वस्तुतः वयम जानीमः एव नेतृत्व दानम
केवलम एकम सामान्यम कार्यम न अस्ति यथा वयम तत्र दृष्टवन्तः कियत् सुंदर रूपेण अनेकेषु स्थलेषु उक्तम अस्ति केवलम उदाहरण रूपेण एव अत्र किंचित उक्तम संस्कृत साहित्य विशेषतया ललित साहित्ये तु यदा वयम पश्यामः मंगलाचरणम् तत्र एषा एव वार्ता अस्ति यदा वयम पश्यामः काव्य शास्त्राणि एषा चर्चा एव कृता अस्ति कीदृशं साहित्यं भवेत् इति अस्माकं काव्यशास्त्र ग्रंथेषु यः नायकः अस्ति तस्य स्वरूपं कथं भवेत् या नायिका अस्ति तस्य स्वरूपं कथं भवेत् सारतः यदि वदामि नेतृत्व दातृभ्यः आवश्यकम् अस्ति श्रवणं मननं निधिध्यासनं कियत् सुंदर रूपेण तत्र युक्तमिदं यत् केवलं वयं न श्रोष्यामः इंद्रियाणां द्वारा केवलं ज्ञानं न प्राप्स्यामः अपितु विचारः अपि अनिवार्यः विमर्शः अपि अनिवार्यः चिंतनम् अपि अनिवार्यम् यः मनुष्यः यः नेता या नेत्री वा यथा इंद्रियाणां द्वारा ज्ञानं प्राप्नोति तत्पश्चात् मननम् अनिवार्यम् कः लाभः कः दोषः किम् उचितम् किम् अनुचितम् इति विचार्य व्यवहारः करणीयः अतेव उक्तम् निधिध्यासनम् यद्यपि वयं वदामः आत्मा अरे वा श्रोतव्यः मन्तव्यः निधिध्यासितव्यः आत्मतत्त्वं तत्र ज्ञानरूपेण एव अस्ति अतेव ज्ञानस्य प्रक्रिया कृते सोपानानि कानि अस्माकं नेतारः जानीयुः तदैव सम्यक् प्रबन्धनं भविष्यति प्रबन्धनस्य एक अंगरूपेण किमपि नास्ति अतेव श्रवणं भवेत् मननं भवेत् निधिध्यासनं भवेत् मित्राणि आशासे यत् संस्कृत वाङ्मये शैक्षिकं नेतृत्वं यस्मिन् विषये अहं किञ्चित् संकेतं दत्तवान् पूर्णं न वयं स्वयं द्रक्ष्यामः इति विमर्शेन नूनं वयं लाभान्वितः भविष्यामः यदि वयं आलोडनं कुर्मः पठामः अत्रैव समापयामि धन्यवादः।